प्रेम्णा वरम् पतिपुरस्मृतिमश्नुवाने नव्याब्जरागसह जन्म मनोज्ञकान्त्या शोभाम् विधायिनि उष्णे गगने पृथिव्या प्रत्यक्षदैवतरमे तव सुप्रभातम्। कृष्णाग्रजेन जगति परिरक्षणार्थम् संस्थापितोऽत्र दिविषद्गणसेव्यदेशे छायाभिनी सहचर्युषशयासनाथा श्रीहर्षवल्यधिपते तव सुप्रभातम्। इन्द्रादिनिर्जरवरः सहितावरोधाः सन्तानपुष्पविलसत्करसम्पुटास्ते त्वद्धर्मनोत्सव कुतूहलचेतनश्च।